श्री गणेशाय नमः, श्री गुरुचरणं, श्री सुब्रह्मण्य स्तुति। षडाननं चंदनलोपितांगं महोरसं दिव्यमयूरवाहनं रुद्रस्य सूनुं सुरलोकनाथं ब्रह्मण्यदेवं शरणं प्रपत्ये। श्री सुब्रह्मण्य भुजंग स्तोत्रम्। सदा बालरूपापि विघ्नात्रिहंत्री महातंति वक्त्रापि पञ्चास्यमान्या विधीन्द्रादि मृग्या गणेशाभिधामे विधत्तां श्रियं कापि कल्याणमूर्तिः। न जानामि शब्दं न जानामि चार्थं न जानामि पद्यं न जानामि गद्यं चिदेका षडास्या हृदित्योत्तते मे मुखानि सरन्ते गिरश्चापि चित्रम्। मयूरादिरूढं महावाक्यगूढं मनोहारिदेहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालं। यदा सन्निधानं गतामानवा मे भवाम्भोधिपारं गतास्ते तदैव इति व्यञ्जयन् सिन्धुतीरेय आस्ते तमीडे पवित्रं पराशक्तिपुत्रं। यथाप्तेस्तरङ्गालयं यान्ति तुङ्गाः तथैवापदः सन्निधौ सेवताम्ने इति वोर्मिपङ्क्ति नृणां दर्शयन्तं सदा भावये हृत्सरोजे गुहं तं। गिरौ मन्निवासे नराये धीरूढाः तदा पर्वते राजते ते धीरूढाः इति वब्रुवन् गन्धशैलाधिरूढः। स देवो मुदे मे सदा षण्मुखोऽस्तु महाबोधितीरे महापापचोरे मुनीन्द्रानुकूले सुगन्धाख्यशैले। गुहायां वसन्तं स्वभासालसन्तं जनार्तिं हरन्तं श्रयामो गुहं तं। लसत्स्वर्णगेहे नृणां कामदोहे सुमस्तोमसच्छन्नमाणिक्यमञ्चे समुद्यत्सहस्रार्कतुल्यप्रकाशं सदा भावये कार्तिकेयं सुरेशम्। रणध्वंसके मञ्चुलेत्यन्तशोणे मनोहारि लावण्यपीयूषपूर्णे मनःषट्पदो मे भवक्लेशतप्तः सदा मोदतां स्कन्दते पादपद्मे। सुवर्णाभदिव्याम्बरे भासमाना क्वणत्किङ्किणी मे कला शोभमाना। लसद्धेमपट्टेन विद्योत्तमानं कटिं भावये स्कन्दते दीप्यमाना। पुलिन्देशकन्यागनाभोगतुङ्गस्तनालिङ्गनासक्तकाश्मीररागं नमस्याम्यहं तारकारे तवोरः स्वभक्तावने सर्वधा सानुरागम्। विधौ क्लिप्तदण्डान् स्वलीलादृताण्डान् निरस्ते भशुण्डान् द्विषत्कालदण्डान् हतेन्द्रादिषण्डान् जगत्राणशौण्डान् सदा ते प्रचण्डान् श्रये बाहुदण्डान्।
सदा शारदा षण्मुखाङ्गाय दिस्युः समुद्यन्तये वस्थिता चेत् समन्तात् सदा पूर्णबिम्बास्कलङ्कैश्च हीनाः तदा त्वन्मुखानां ब्रुवे स्कन्दसाम्यम् स्फुरन्मन्दहासैसहंसानि सञ्चत् कटाक्षावलीभृङ्गसङ्गोज्ज्वलानि सुधास्यन्ति बिम्बाधराणि शसूनो तवालोकये षण्मुखाम्भोरुहाणि विशालेषु कर्णान्तदीर्घेष्वजस्रम् दयास्यन्दिषु द्वादशस्वीक्षणेषु मयीषत्कटाक्षसकृत्पादितश्चेत् भवेत्ते दयाशीलकानामहानिः सुतीक्ष्णोद्भवो मेऽसि जीवेति षड्धा जपन्मन्त्रमीशो मुदा जिग्रतेयान् जगद्भारभृद्भ्यो जगन्नाथतेभ्यः किरीटोज्ज्वलेभ्यो नमो मस्तकेभ्यः स्फुरद्रत्नकेयूरहाराभिरामः चलत्कुण्डलश्रीलसद्गण्डभागः कटौ पीतवासाः करे चारुशक्तिः पुरस्तान् ममास्तां पुरारेस्तनूजः इहायाहि वस्तेति हस्तान् प्रसार्या ह्वयत्यादराश्चङ्करे मातुरङ्कात् समुत्पत्य तातं श्रयन्तं कुमारं हराश्लिष्टगात्रं भजे बालमूर्तिम् कुमारेश सूनो गुहस्कन्धसेना पते शक्तिपाणे मयूराधिरूढ पुलिन्दात्मजाकान्तभक्तार्तिहारिन् प्रभूतारकारे सदा रक्ष मां त्वम् प्रशान्तेन्द्रिये नष्टसंज्ञे विचेष्टे कपोद्गारिवक्त्रे भयोत्कम्पिगात्रे प्रयाणोन्मुखे मय्यनाथे तदानीं द्रुतं मे दयालो भवाग्रे गुहत्वम् कृतान्तस्य दूतेषु चण्डेषु गोपात् दहच्चिन्धिबिन्धीति मां तर्जयत्सु मयूरं समारुह्य मा भैरिति त्वं पुरःशक्तिपाणिर्ममायाहि शीघ्रम् प्रणम्यासकृत्पादयोस्ते पतित्वा प्रसाद्य प्रभो प्रार्थयेनेकवारं न वक्तुं क्षमोऽहं तदानीं कृपाब्धे न कार्यान्तकाले मनागप्युपेक्षा सहस्राण्डभोक्ता त्वया शूरनामा हतस्तारकः सिंहवक्त्रश्च दैत्यः ममान्तर्हृदि स्थं मनक्लेशमेकं नहंसि प्रभो किं करोमि क्वयामि अहं सर्वदा दुःखभारावसन्नो भवान् दीनबन्धुस्त्वदन्यं न याचे भवद्भक्तिरोधं सदा क्लिप्तबाधं ममाधिं द्रुतं नाशयो मासु तत्त्वम् अपस्मारकुष्ठक्षयाशक्प्रमेहः ज्वरोन्मादगुल्मादिरोगा महान्तः पिशाशाश्च सर्वे भवद्भक्तबोधिं विलोक्य क्षणात् तारकारे द्रवन्ते धृषिस्कन्दमूर्तिश्रुतौ स्कन्दकीर्तिः
मुखे मे पवित्रं सदा तच्चरित्रं करे तस्य कृत्यं वपुस्तस्य भृत्यं गुहे संतुलीना ममाशेषभावाः मुनीनामुताहो नृणां भक्तिभाजा अभीष्टप्रदा सन्ति सर्वत्र देवाः नृणामत्यजानाम् अपि स्वार्थदाने गुहाद्यैव मन्यं न जाने न जाने कलत्रं सुता बन्धुवर्गपशुर्वा नरो वात नारी गृहे ये मदीयाः यजन्तो नमन्तस्तुवन्तो भवन्तं स्मरन्तश्च ते सन्तु सर्वे कुमार मृगाः पक्षिणो दंशकाये चतुष्टाः तथा व्याधयो बाधकाये मदंगे भवच्छक्ति तीक्ष्णाग्रभिन्ना सुदूरे विनश्यन्तु ते चूर्णितक्रौञ्जशैल जनित्री पिता च स्वपुत्रापराधं सहेतेन किं देवसेनाधिनात अहं चाति बालो भवान् लोकनाथः क्षमस्वापराधं समस्तं महेश नमः केकिने शक्तये चापि तुभ्यं नमच्चागतुभ्यं नमः कुक्कुटाय नमः सिन्धवे सिन्धुदेशाय तुभ्यं पुनस्कन्दमूर्ते नमस्ते नमोस्तु जयानन्दभूमन् जयापारधामन् जयामोहकीर्ते जयानन्दमूर्ते जयानन्दसिन्धो जयाशेषबन्धो जय त्वं सदा मुक्तिदानेश सूनो भुजङ्गाख्यवृत्तेन क्लिप्तं स्तवं यः पठेत् भक्तियुक्तो गुहं सम्प्रणम्य सुपुत्रान् कलत्रं धनं दीर्घमायुः लभेत् स्कन्दसायुज्यमन्ते नरः सः श्री सुब्रह्मण्य भुजङ्गस्तोत्रं सम्पूर्णम्।